नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। गतदिने वेदस्तुतिनामधेयस्य अध्यायस्य 17 श्लोकः विचारितः श्रीधरस्वामिनः टीकाम् आश्रित्य। अद्य 18 श्लोकः वर्तते। स श्लोकः एवमस्ति: उदरमुपासते यऋषिवर्त्मसु पूर्पदृशः परिसरपद्धतिं हृदयमारुणयोदहरं तत उदगादनन्त तव धाम शिरः परमं पुनरिह यत्समेत्य न पतन्ति कृतान्तमुखे। उदरमुपासते यऋषिवार्त्मसु कूर्पदृशः परिसरपद्धतिं हृदयमारुणयोदहरं तत उदगादनन्त तव धाम शिरः परमं पुनरिह यत्समेत्य न पतन्ति कृतान्तमुखे। अस्मिन् पद्ये भगवतः सोपाधिकम् उपासनं प्रतिपाद्यते। अस्य पद्यस्य अवतरणवाक्यं वर्तते श्रीधरस्वामिनः एवं तावत् सर्वात्मके परमेश्वरे। परमेश्वरः परमात्मा सर्वात्मको विराजते। तस्मिन् परमेश्वरे सर्वश्रुति समन्वयेन सर्वासां श्रुतीनां वेदानां समन्वयेन तात्पर्य विषयत्वेन सर्वात्मकः परमेश्वरः एव समासां श्रुतीनां तात्पर्य विषयः। अतः तत्रैव सर्वासां श्रुतीनां समन्वयः। अतः वदति सर्वात्मके परमेश्वरे सर्वश्रुति समन्वयेन सद्भजनीयत्वम् उक्त्वा। 17 श्लोके प्रतिपादितं यत् परमात्मा सद्भजनीयः, सद्भिः एव भजनीयः सेवनीयः वर्तते। असतां मनः तत्र न रमते। अतः सद्भजनीयत्वं
उक्तम सप्तदशे श्लोके। अतः सद्भजनीयत्वम् उक्त्वा इति स्वामिना प्रतिपादितम्। पुनः तत्रैव सप्तदश श्लोके उक्तम यत् ये अभक्ताः तेषां जीवनं मृषा वर्तते। अतः सफलं जीवनं ते न क्षपयन्ति, दुःखमयम् एव जीवनं तेषां भवति। अतः अभक्तानां तत्र निन्दापि प्रतिपादिता। एवं सद्भजनीयत्वं सद्भिर्भजनीयत्वं परमेश्वरस्य उक्त्वा अभक्तानां निन्दया च तदेव दृढीकृत्य सद्भजनीयत्वम् एव यद् भगवतः वर्तते तदेव अभक्तजनानां निन्दया दृढं क्रियते। अभक्तानां या निन्दा कृता अनया निन्दया पूर्वस्मिन् श्लोके सद्भजनीयत्वम् एव दृढं कृतम्। अभक्ताः परमेश्वरं न भजन्ति अपितु सन्तः भक्ताः एव भजन्ति। एवं सद्भजनीयत्वम् उक्त्वा अभक्तनिन्दया च तदेव दृढीकृत्य इदानीं पूर्वस्मिन् श्लोके यद् विहितं तस्य चर्चा यदुक्तं तस्य चर्चा अत्र स्वामिना विधीयते। यत् पूर्वस्मिन् श्लोके मुख्य रूपेण प्रतिपादितं भगवान् सद्भिः एव भजनीयः इति। इदानीम् अग्रिमं यत् पद्यं वर्तते तत्र सगुण रूपे परमात्मनि यस्य महिमा अनवगाह्यः वर्तते। अतः अनवगाह्य महिमनि अनवगाह्यः महिमा तस्य सगुणं यत् स्वरूपं वर्तते तस्य अपि महत्वं न वक्तुं शक्यते, बुद्ध्या चिन्तयितुम् अपि न शक्यते यत् कियन्ति ब्रह्माण्डानि सन्ति, कियन्ति तत्त्वानि सन्ति, कियन्तः जीवाः सन्ति। अतः अनवगाह्य महिमा सगुणः अपि परमात्मा वर्तते। तर्हि निर्गुणस्य कृते किं वक्तव्यम्? अतः लिख्यते यत्र कि अनवगाह्य महिमनि प्रथमं तावत् उपाध्यालम्बनम् उपासनम् अत्र प्रतिपादयति भगवान् व्यासः। उपाधयः शरीराणि अन्यानि च अनन्तानि सन्ति, अनन्ताः उपाधयः सन्ति। अतः केचन भक्ताः कुत्रचित् उपाधौ तेन उपाधिना परिच्छिन्नम् इव भासमानं परमात्मानं उपासन्ते। ते उपाधि
परिच्छिन्न परमात्मोपासकाः के विराजन्ते एतस्य चर्चा अत्र 18 श्लोके वर्तते। अतः अस्य श्लोकस्य पदं यत् वर्तते तस्य पदस्य पदार्थस्य च परिचयः अद्य विधीयते। उदरम, उदर शब्दः अस्ति। उदर शब्दस्य अर्थः प्रसिद्धः। उदरपूर्तये एव सर्वे सांसारिकाः व्यग्राः उद्विग्नाः भवन्ति। अतः उदर शब्दस्य अर्थः पृथक् अत्र न वक्तव्यः। उदरम् उपासते। उदर शब्दः द्वितीयान्तः वर्तते। अत्र टीकायाम् उदर शब्दस्य अर्थः विधीयते। उदरं वर्तते आलम्बनं यस्य तद् ब्रह्म उपासते। तद् ब्रह्म यत् उदरेण परिच्छिन्नं वर्तते। तर्हि उदर परिच्छिन्नं ब्रह्म उपासते। उदरम एव ब्रह्म मत्वा केचन उपासनां कुर्वन्ति। अत्र उदर शब्दस्य भावार्थः लिखितः मणिपूरकस्थम्। योग शास्त्रे तंत्र शास्त्रे सौंदर्य लहर्यादौ च उक्तं वर्तते यत् समयवादिनः समयिनः ये तांत्रिकाः भवन्ति ते आन्तरम् उपासनं कुर्वन्ति। अतः शरीरे षट् चक्राणां व्यवस्था कृता वर्तते। तत्र मूलाधारः, स्वाधिष्ठानं, मणिपूर चक्रम, अनाहतम चक्रम, विशुद्धि चक्रम, आज्ञा चक्रम चेति षट् चक्राणि सन्ति। तत्र प्रतिपादितं वर्तते यत् ब्रह्मरूपा या ब्रह्मणः शक्तिरूपा कुंडलिनी सार्धत्रिबलया मूलाधारे वर्तते। तामेव समुत्थाप्य षट्चक्र भेदन द्वारा सहस्रार चक्रम वर्तते भ्रूमध्यस्य उपरि। तत्र परमात्मना शिवेन योजयन्ति इति उपासना पद्धति काचन वर्तते। तत्र केचन मूलाधारे उपासनां कुर्वन्ति, केचन स्वाधिष्ठाने, केचन मणिपूरे। तो मणिपूर चक्रम यत् वर्तते तत् उदरे वर्तते, नाभि समीपे वर्तते।
तो नाभेः उदरस्थत्वात् तत्रैव मणिपूरचक्रस्य च स्थितत्वात् अत्र उदर शब्देन मणिपूरचक्रम उच्यते। मणिपूरचक्रम अर्थात मणिपूरस्थाने परिच्छिन्नं मणिपूरचक्रोपाधिं ब्रह्म केचन उपासते इति उदर शब्दस्य अत्र अर्थः जातः। उदरालम्बनं ब्रह्म, उदरावच्छिन्नं मणिपूरचक्रावच्छिन्नं ब्रह्म इति उदर शब्दस्य अर्थः। अग्रे अस्ति उपासते, उप उपसर्गः वर्तते, आस उपवेशने धातुः वर्तते। तो उपासते, उपासाते, उपासते इति रूपं भवति। तर्हि लट् लकारस्य प्रथम पुरुषस्य बहुवचनान्तं रूपं वर्तते उपासते। आस धातोः अर्थः वर्तते उपवेशनम्, हिंदी भाषायां बैठना इति उच्यते। किंतु उपसर्ग उप उपसर्गः यदा अत्र योज्यते तदा तस्य अर्थः उपासनं, ध्यानम्। उपासते इति पदस्य अर्थः ध्यायन्ति। सगुण ब्रह्म मने उपाधि परिच्छिन्न ब्रह्मणि मानस व्यापारः, मनसः योजनम् अत्र उपासनं वर्तते। तो उपासते इति उपासनां कुर्वन्ति, ध्यायन्ति, स्वचित्तं स्थापयन्ति, मनः व्यापारं कुर्वन्ति इति उपासते शब्दस्य अर्थः। अग्रे वर्तते यः। यः अत्र नास्ति, अत्र वर्तते ये। यः, यौ, ये। ये इति प्रथमा बहुवचनान्तं यद शब्दस्य अस्ति। यद इति सर्वनाम वर्तते, तस्य प्रथमा बहुवचनान्तं रूपम् अस्ति ये। तो ये इत्यत्र एकारः अस्ति। अत्र एकारस्य अत्र एचो यवा यावः इति व्याकरण सूत्रेण अय आदेशः भवति। यतः अग्रे ऋषि वर्त्मसु इति पदे रि इति अच वर्तते। तर्हि एकारस्य स्थाने यदा अय जातः तदा यय इति अभवत्। पुनः यय इति जातं तदा यकारस्य लोपः शाकल्यस्य इति सूत्रेण लोपः विधीयते। तो य ऋषि यकार लोपस्य असिद्धत्वेन पुनः अत्र स्वर संधिः आद्गुणः इति गुणसंधिः न प्रवर्तते। तर्हि पदच्छेदः कर्तव्यः ये उपासकाः, ये केचन सन्ति। अग्रे वर्तते ऋषि वर्त्मसु। ऋषि शब्देन अत्र मंत्रद्रष्टारः ऋषयः ध्यानवन्तः समाख्यानवन्तः ये पुरुषाः ते गृह्यन्ते। तर्हि ऋषीणां वर्तमन शब्दः नकारान्तः वर्तते। वर्त्म
वर्त्मनि वर्त्मानि इति रूपं भवति। सप्तम्याः बहुवचने रूपं भवति वर्त्मसु। वर्त्मन् शब्दस्य अर्थः मार्गः वर्तते। तो ऋषीणां वर्त्मानि, ऋषीणां मार्गाः, ऋषि वर्त्मानि, तेषु ऋषि वर्त्मसु। अत्र ऋषीणाम् इति षष्ठ्यन्तस्य पदस्य वर्त्मन् इत्यनेन षष्ठी तत्पुरुषः समासः जातः। ऋषीणां मार्गेषु इति अर्थः। ऋषीणां मार्गः कः वर्तते? ऋषयः केन मार्गेण गच्छन्ति? यदि कश्चन नवीनं मार्गं निर्माति तत्र हानिः अपि संभाव्यते। अतः ऋषीणां मार्गः वस्तुतः संप्रदायः वर्तते, परंपरा वर्तते, पारंपर्यक्रमागतः इति यदुक्तं। तो ऋषीणां वर्त्मसु अत्र स्वामिना लिख्यते ऋषीणां संप्रदाय मार्गेषु। संप्रदायः उच्यते परंपरा प्राप्तं ज्ञानम्। यह पदार्थः सम्यक् प्रददाति, बोधयति। एकस्य द्वित्राणां त्रयाणां च पुरुषाणां भ्रमः भवितुम् अर्हति, किन्तु आसृष्टेः या प्रवर्तमाना परंपरा तत्र भ्रमस्य संभावना नास्ति। अतः ऋषीणां संप्रदायेषु, ऋषीणां संप्रदाय रूपेषु मार्गेषु इति ऋषि वर्त्मसु इति पदस्य अर्थः भवति। अग्रे वर्तते कूर्पदृशः। कूर्पदृश इति तालव्यषकारान्तः अयं शब्दः प्रथमायाः बहुवचनान्तं वर्तते। दृश शब्दः यद्यपि संस्कृते स्त्रीलिङ्गः, किन्तु समासे यदा शब्दाः आयान्ति तेषां शब्दानां स्वतन्त्रं यत् लिङ्गं तत् प्रायेण परिवर्तितं भवति। अतः अत्र समासः वर्तते। अतः कूर्पदृश इति समासः अत्र वर्तते। तर्हि बहुव्रीहिः समासः कर्तव्यः। कूर्पशब्दस्य अर्थः कोशे भ्रूमध्यस्थम् इति विद्यते। तर्हि कोशाधारेण शब्दकल्पद्रुमादीन् कोशान् आश्रित्य
अर्थः यदि क्रियते तर्हि यत्र भ्रूमध्यस्था कूर्पा भ्रूमध्यस्था दृक् दृष्टिः नेत्रं येषां ते कूर्पदृशः। भ्रूमध्ये येषां दृष्टिः भवति यथा सिद्धासनं भवति सिद्धासने भ्रूमध्ये दृष्टिः स्थाप्यते इति अर्थः अपि कर्तुं शक्यते, किन्तु प्रकृतानुरोधेन अत्र स्वामिना कूर्प शब्दस्य अर्थः कृतः शर्करा रजः पाषाणकणाः प्रस्तरकणाः ये भवन्ति तेषामपि सूक्ष्मः कणः यथा धूलिकणः उच्यते तथा पाषाणकणः पाषाणकणः पाषाणस्य अति सूक्ष्मः अवयवः इति कूर्प शब्दस्य अर्थः अत्र कृतं वर्तते। लिखति स्वामी कूर्पं शर्करा रजः तत् शर्करा रजः येषां दृशि अक्षिषु वर्तते ते सन्ति कूर्पदृशः। येषां नेत्रे पाषाणकणाः सन्ति ते सन्ति कूर्पदृशः। तर्हि कूर्पाणि पाषाण कणरजांसि येषां दृक्षु दृष्टिषु भवति ते भवन्ति कूर्पदृशः। यस्य नेत्रे धूलिकणः पाषाणकणः वा एकः अपि पतति स अश्रुणा प्रपूरितनयनः भवति किमपि यत् पश्यति तत् सम्यक् रूपेण न पश्यति स्थूला तस्य दृष्टिः जायते। अतः कूर्पदृशः इत्यस्य फलितः अर्थः जातः स्थूलदृष्टयः। येषां दृष्टिः येषां बुद्धिः स्थूला वर्तते सूक्ष्मं पदार्थं ग्रहीतुं येषां दृक् समर्था नास्ति ते सन्ति कूर्पदृशः स्थूलाक्षाः। एवं अत्र कूर्पदृशः इति पदस्य अर्थः वर्तते। श्रीधर स्वामी यत्र श्रुति वाक्यं स्मारयति यत्र उदर ब्रह्मणः उपासकानां चर्चा वर्तते। तत्र श्रुतौ
सार्कराक्षाः इति प्रयुक्तम्। यत् सार्कराक्षाः ये सन्ति शर्करया मने पाषाणकणेन युक्तं वर्तते अक्षि नेत्रं येषां ते शार्कराक्षाः स्थूलदृशः। अतः वदति शार्कराक्षा इति श्रुतिपदस्य प्रतिपदं कूर्पदृशः इति। तर्हि कूर्पदृशः इति पदस्य अर्थः जातः स्थूलदृष्टयः, स्थूलबुद्धयः। स्थूला बुद्धिः यस्य भवति स सूक्ष्मं तत्त्वं ज्ञातुं न प्रभवति। एकम् आख्यानकं वर्तते। कश्चित् अतीव दुर्बलः श्वशुरालयं गतः। तदा अतिस्थूलः तस्य श्यालः आगतः। अंधकारे सः प्रकोष्ठस्य एक कोणे उपविष्टः आसीत्। तदा श्यालः वदति, मया श्रुतं प्रागुणः आगतः, किन्तु मम प्रागुणः तादृशः वर्तते, सूक्ष्मः वर्तते, स मया न अवलोक्यते। अतः प्रतीयते प्रागुणो गुणवत् कोणे सूक्ष्मत्वात् नैवावलोक्यते। प्रागुणः गुणः भवति काष्ठ कृमिः यः वर्तते तेन छिन्नः। छिन्नं यत् काष्ठं तस्य काष्ठस्य धूलिः गुणशब्देन उच्यते। अतः सूक्ष्मत्वात् नैवावलोक्यते। तर्हि तत्र प्रागुणिकेन उक्तं न हि स्थूलदृशः पुंसः सूक्ष्मे बुद्धिः प्रजायते। स्थूलदृशः ये भवन्ति स्थूलबुद्धयः तेषां दृक् तेषां ज्ञानं सूक्ष्मे न प्रवर्तते। अतः यत्र कूर्पदृशः ये भवन्ति तर्हि एकं वाक्यम् अत्र जातं यत् ये कूर्पदृशः सन्ति, स्थूलदृष्टयः सन्ति, ते उदरम् उपासते। ते अपि ऋषयः एव सन्ति। तो ऋषिवर्त्मसु ऋषीणां संप्रदायेषु ये स्थूलदृष्टयः ते उदरम उदरालंबनम मने उपाध्यवच्छिन्नम मणिपूरस्थितं ब्रह्म उपासते ध्यायन्ति इति प्रथमं यत् वाक्यं वर्तते तस्य अर्थः अपि अद्य प्रतिपादितः। पुनः कूर्पशब्दस्य द्वितीयः अर्थः क्रियते सूक्ष्मम्। सूक्ष्मा दृक् येषां ते सूक्ष्मदृशः तीक्ष्णबुद्धयः ये सन्ति ते उदरम् उपासते। तर्हि प्रश्नः भवति सूक्ष्मदृशः ये भवन्ति ते तु उपाधिपरिच्छिन्नं तत्रापि उदरावच्छिन्नं मणिपूरचक्रे स्थितं ब्रह्म कथम् उपासते। तर्हि
व्याख्यान्तरं विधाय अत्र स्वामिना उच्यते यद्वा कूर्पं सूक्ष्मं सूक्ष्मदृशः इत्यर्थः। तत्र तेषां सूक्ष्मा दृष्टिः अस्ति। सूक्ष्मं निरवच्छिन्नं परमात्मानं प्रवेष्टुं कामाः ते पूर्वम् उपाध्यवच्छिन्नं ब्रह्म उपासते। ते जानन्ति यत् इदमेव मदीयम् अधिगन्तव्यं मदीयं लक्ष्यम् एतदेव नास्ति इतः परम् अग्रेपि निरवच्छिन्नं सर्वसर्वात्मकं परमात्मा अस्ति। उपासते ते उपाध्यवच्छिन्नं ब्रह्म, किन्तु तेषां दृक् सूक्ष्मा वर्तते। तत्र निरवच्छिन्ने प्रवेशं कर्तुं सूक्ष्मे प्रवेशं कर्तुम् उपाध्यवच्छिन्ने ब्रह्मणि ते स्वकीयं चित्तं स्थापयन्ति। यथा कस्यचित् भवनस्य समुत्तुङ्गम् अन्तिमं तलम् अधिरोढुं समीहते, तदा पूर्वं प्रथमे सोपाने स्वकीयं चरणं न्यस्यति। तथैव किन्तु लक्ष्यं तत्र वर्तते। किन्तु ये वदन्ति नहीं उदरावच्छिन्नम् एव ब्रह्म भवति, अत्रैव ब्रह्म वर्तते, तत्र नास्ति, अन्यत्र कुत्रापि नास्ति। ते वस्तुतः कूर्पदृशः सन्ति, स्थूलदृशः सन्ति। एवं कूर्पदृशः इति पदस्य द्विधा व्याख्यानेन साहित्यशास्त्रदृशा अत्र श्लेषालङ्कारः अङ्गीकर्तुं शक्यते, अथवा द्वयोः मध्ये यदि एकः एव अर्थः गृह्यते तदा अपरस्य अर्थस्य अप्रकृतत्वेन व्यङ्ग्यतापि भवितुम् अर्हति। किन्तु सूक्ष्मदृष्ट्या विचारे कृते सति श्लेषः यत्र स्वीकर्तुं शक्यते। द्वयोः अर्थयोः अत्र प्रकृतत्वेन विवक्षितत्वात्। अतएव ये अर्चादौ एव वदन्ति अत्रैव ब्रह्म वर्तते, अत्रैव परमात्मा वर्तते, अस्यामेव मूर्तौ अस्ति, अन्यत्र कुत्रापि नास्ति, तादृशाः उपासकाः ये विराजन्ते ते वस्तुतः कूर्पदृशः स्थूलदृशः सन्ति। किन्तु ये अर्चां मूर्तिं सूक्ष्मे निरवच्छिन्ने प्रवेशाय तत्र स्वचित्तं व्यापारयन्ति, ध्यायन्ति मूर्त्यवच्छिन्नं प्रतिमावच्छिन्नं परमात्मानं ये ध्यायन्ति तेऽपि वस्तुतः सूक्ष्मदृशः एव सन्ति। एवम् अत्र एकं वाक्यं जातं, ये ऋषिवर्त्मसु ऋषीणां परम्परासु ये ऋषयः कूर्पदृशः ऋषयः स्थूलाक्षाः ऋषयः अथवा सूक्ष्मदृशः ऋषयः उदरम् उपासते। एवं अत्र उद्देश्य विधेय भावः अपि कर्तुं शक्यते कि ऋषिवर्त्मसु ये उदरम् उपासते ते इति पदम् अत्र अध्याहार्यम्। ते कूर्पदृशः सन्ति, स्थूलदृशः सन्ति,
अथवा सूक्ष्मे प्रवेशाय स्थूलम आश्रयन्ते अतः स्थूलदृशः सूक्ष्मदृशः ते सन्ति। तो ये ऋषीणां परंपरासु उदरावच्छिन्नं मणिपूर चक्रस्थं ब्रह्म परमात्मानम् उपासते ते कूर्पदृशः स्थूलदृशः यदि ते वदन्ति उदरावच्छिन्नम् एव ब्रह्म भवति अन्यत् न भवति, अन्य इतोपि अधिकं वर्तते इति ये ज्ञात्वा तथा कुर्वन्ति ते वस्तुतः सूक्ष्मदृशः एव सन्ति। तर्हि अद्य एकम् इदं यद् वाक्यं वर्तते तत् स्वामिनः अनुसारेण व्याख्यातं। तो उदरमुपासते य ऋषिवर्त्मसु ते कूर्पदृशः। अद्य तावदेव। एवं ओम शांति शांति शांति।